ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां चतुर्दशः पाठः। चतुर्दशः अकारान्तः पुल्लिङ्गः, चतुर्दश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं। चतुर्दशः विशेषणं, पाठः विशेष्यः। चत्वारः च दश च चतुर्दश, चतुर्दशानां पूरणः चतुर्दशः। 14वां पाठ। सारमेयः अकारान्तः पुल्लिङ्गः, सारमेय शब्दः प्रथमा विभक्तिः एकवचनं। कुत्ता। एषः सारमेयः, एषः सर्वनाम पुल्लिङ्ग, एतत् शब्दः प्रथमा विभक्तिः एकवचनं। सारमेयः अकारान्तः पुल्लिङ्गः, सारमेय शब्दः प्रथमा विभक्तिः एकवचनं। एषः विशेषणं, सारमेयः विशेष्यः। जनाः गृहे पालयन्ति, सारमेयं। जनाः अकारान्तः पुल्लिङ्गः, जनशब्दः प्रथमा विभक्तिः बहुवचनं। गृहे अकारान्तः नपुंसकलिङ्ग, गृहशब्दः सप्तमी विभक्तिः एकवचनं। पालयन्ति पालरक्षणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। सारमेयम् अकारान्तः पुल्लिङ्गः, सारमेय शब्दः द्वितीया विभक्तिः एकवचनं। लोग कुत्ते को घर में पालते हैं। रक्षति च असौ तेषां गृहं। रक्षति रक्षपालने धातुः लट् लकार प्रथमपुरुषः एकवचनं। च अव्ययः। असौ सर्वनाम पुल्लिङ्ग, अदस् शब्दः प्रथमा विभक्तिः एकवचनं। तेषां सर्वनाम पुल्लिङ्ग, तत् शब्दः षष्ठी विभक्तिः बहुवचनं। गृहम् अकारान्तः नपुंसकलिङ्ग, गृहशब्दः द्वितीया विभक्तिः एकवचनं। और वह उनके घर की रक्षा करता है। अपूपम मांसं च सारमेयः भक्षयति। अपूपम अकारान्तः पुल्लिङ्गः, अपूपशब्दः द्वितीया विभक्तिः एकवचनं। मांसम् अकारान्तः नपुंसकलिङ्ग, मांसशब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः। सारमेयः अकारान्तः पुल्लिङ्गः, सारमेय शब्दः प्रथमा विभक्तिः एकवचनं। भक्षयति भक्ष अदने धातुः लट् लकार प्रथमपुरुषः एकवचनं। कुत्ता रोटी और मांस को खाता है। रात्रौ पालकस्य गृहद्वारे तिष्ठति, भषति च। रात्रौ इकारान्तः स्त्रीलिङ्गः, रात्रिशब्दः सप्तमी विभक्तिः एकवचनं। पालकस्य अकारान्तः पुल्लिङ्गः, पालकशब्दः षष्ठी विभक्तिः एकवचनं। गृहद्वारे अकारान्तः नपुंसकलिङ्ग, गृहद्वारशब्दः सप्तमी विभक्तिः एकवचनं। तिष्ठति स्थागतिनिवृत्तौ धातुः लट् लकार प्रथमपुरुषः एकवचनं। भषति भष भर्त्सने धातुः लट् लकार प्रथमपुरुषः एकवचनं। च अव्ययः। पालयति इति पालकः। गृहस्य द्वारं गृहद्वारं, तस्मिन् गृहद्वारे। रात्रि में मालिक के घर के द्वार पर ठहरता है और भौंकता है। अस्य भषणेन तत्र न आगच्छन्ति चोराः। अस्य सर्वनाम पुल्लिङ्ग, इदं शब्दः षष्ठी विभक्तिः एकवचनं। भषणेन अकारान्तः नपुंसकलिङ्ग, भषणशब्दः तृतीया विभक्तिः एकवचनं। तत्र अव्ययः, न अव्ययः। आगच्छन्ति आङ् पूर्वक गम्लृ गतौ धातुः लट् लकार प्रथमपुरुषः बहुवचनं। चोराः अकारान्तः पुल्लिङ्गः, चोरशब्दः प्रथमा विभक्तिः बहुवचनं। इसके भौंकने से वहाँ चोर नहीं आते हैं। दिवा असौ कञ्चित् कालं स्वपिति। दिवा अव्ययः। असौ सर्वनाम पुल्लिङ्ग, अदस् शब्दः प्रथमा विभक्तिः एकवचनं। कञ्चित् अव्ययः। कालम् अकारान्तः पुल्लिङ्गः, कालशब्दः द्वितीया विभक्तिः एकवचनं। स्वपिति ईश्वपशये धातुः लट् लकार प्रथमपुरुषः एकवचनं। वह दिन में कुछ समय सोता है। अत्र प्रवहति प्रस्रवः। अत्र अव्ययः। प्रवहति प्रपूर्वक वह प्रापणे धातुः लट् लकार प्रथमपुरुषः एकवचनं। प्रस्रवः अकारान्तः पुल्लिङ्गः, प्रस्रवशब्दः प्रथमा विभक्तिः एकवचनं। यह धारा बह रही है। एतदुपरि अयं दारुफलकस्य सेतुः। एतदुपरि अव्ययः। अयं सर्वनाम पुल्लिङ्ग, इदं शब्दः प्रथमा विभक्तिः एकवचनं। दारुफलकस्य अकारान्तः नपुंसकलिङ्ग, दारुफलकशब्दः षष्ठी विभक्तिः एकवचनं। सेतुः उकारान्तः पुल्लिङ्गः, सेतुशब्दः प्रथमा विभक्तिः एकवचनं। अयं विशेषणं, सेतुः विशेष्यः। दारुणः फलकं दारुफलकं, तस्य दारुफलकस्य।
इसके ऊपर यह लकड़ी के फट्टे की पुल है। एतस्मिन् सेतौ तिष्ठति एषः सारमेयः। एतस्मिन् सर्वनाम पुल्लिंग एतत् शब्दः सप्तमी विभक्तिः एकवचनं। सेतौ उकारान्तः पुल्लिंगः सेतु शब्दः सप्तमी विभक्तिः एकवचनं। तिष्ठति स्थागतिनिवृत्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। एषः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। सारमेयः अकारान्तः पुल्लिंगः सारमेय शब्दः प्रथमा विभक्तिः एकवचनम्। एतस्मिन् विशेषणं सेतौ विशेष्यः। एषः विशेषणं सारमेयः विशेष्यः। यह कुत्ता इस पुल पर ठहरता है। धारयति च अपूपम मुखेन। धारी धातुः लट् लकार प्रथम पुरुषः एकवचनं। च अव्ययः अपूपम अकारान्तः पुल्लिंगः अपूप शब्दः प्रथमा विभक्तिः एकवचनं। मुखेन अकारान्तः नपुंसकलिंग मुख शब्दः तृतीया विभक्तिः एकवचनम्। और मुख से रोटी को पकड़ता है। प्रवाहस्य एकस्मात् तटात् अन्यं तटम् अयं गच्छति। प्रवाहस्य अकारान्तः पुल्लिंगः प्रवाह शब्दः षष्ठी विभक्तिः एकवचनम्। एकस्मात् संख्यावाची एक शब्दः पंचमी विभक्तिः एकवचनं। तटात् अकारान्तः पुल्लिंगः तट शब्दः पंचमी विभक्तिः एकवचनम्। अन्यं सर्वनाम पुल्लिंग अन्यत् शब्दः द्वितीया विभक्तिः एकवचनम्। तटम् अकारान्तः पुल्लिंगः तट शब्दः द्वितीया विभक्तिः एकवचनम्। अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं। गच्छति गम्लरि गतौ धातुः लट् लकार प्रथमपुरुषः एकवचनम्। एकस्मात् विशेषणं तटात् विशेष्यः। अन्यं विशेषणं तटं विशेष्यः। यह प्रवाह के एक तट से दूसरे तट को जाता है। अकस्मात् तिष्ठति सेतोः मध्यभागे। अकस्मात् अव्ययः। तिष्ठति स्थागति निवृत्तौ धातुः लट् लकार प्रथमपुरुषः एकवचनं। सेतोः उकारान्तः पुल्लिंगः सेतु शब्दः षष्ठी विभक्तिः एकवचनं। मध्यभागे अकारान्तः पुल्लिंगः मध्यभाग शब्दः सप्तमी विभक्तिः एकवचनम्। मध्यः भागः मध्यभागः तस्मिन् मध्यभागे। अकस्मात् सेतु के मध्य भाग में ठहरता है। पश्यति च आत्मनः प्रतिबिंबं जले। पश्यति दृशिर प्रेक्षणे धातुः लट् लकार प्रथम पुरुषः एकवचनं। च अव्ययः। आत्मनः नकारान्तः पुल्लिंगः आत्मन शब्दः षष्ठी विभक्तिः एकवचनं। प्रतिबिंबम् अकारान्तः पुल्लिंगः प्रतिबिंब शब्दः द्वितीया विभक्तिः एकवचनं। जले अकारान्तः नपुंसकलिंग जल शब्दः सप्तमी विभक्तिः एकवचनम्। और जल में अपने प्रतिबिंब को देखता है। तदा अयं चिंतयति। तदा अव्ययः। अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं। चिंतयति चिति संजाने धातुः लट् लकार प्रथम पुरुषः एकवचनं। तब यह सोचता है। आह अन्यः कोऽपि कुक्कुरः अत्र विद्यते। आह अव्ययः। अन्यः सर्वनाम पुल्लिंग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः। कुक्कुरः अकारान्तः पुल्लिंगः कुक्कुर शब्दः प्रथमा विभक्तिः एकवचनम्। अत्र अव्ययः। विद्यते विदसत्तायां धातुः लट् लकार प्रथम पुरुषः एकवचनम्। अन्यः कः विशेषणे कुक्कुरः विशेष्यः। ओहो यहाँ कोई दूसरा कुत्ता भी है। अस्य मुखे वर्तते अपूपः। अस्य सर्वनाम पुल्लिंग इदं शब्दः षष्ठी विभक्तिः एकवचनं। मुखे अकारान्तः नपुंसकलिंग मुख शब्दः सप्तमी विभक्तिः एकवचनं। वर्तते वृत्तुवर्तने धातुः लट् लकार प्रथम पुरुषः एकवचनं। अपूपः अकारान्तः पुल्लिंगः अपूप शब्दः प्रथमा विभक्तिः एकवचनं। इसके मुख में रोटी है। अपहरामि एनम् अहम् इति। अपहरामि अपपूर्वक हिरि हरणे धातुः लट् लकार उत्तम पुरुषः एकवचनम्। एनम् सर्वनाम पुल्लिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनम्। अहम्
सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। इसको मैं छीनता हूँ। तथा कर्तुम् अयं कुक्कुरः उद्घाटयति मुखम्। तथा अव्ययः कर्तुम् अव्ययः अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं कुक्कुरः अकारान्तः पुल्लिंगः कुक्कुर शब्दः प्रथमा विभक्तिः एकवचनम् उद्घाटयति उत्पूर्वक घट संघाते धातुः लट् लकार प्रथम पुरुषः एकवचनं मुखम् अकारान्तः नपुंसकलिंग मुख शब्दः द्वितीया विभक्तिः एकवचनम्। अयं विशेषणं कुक्कुरः विशेष्यः। वैसा करने को यह कुत्ता मुख खोलता है। तत्क्षणे एव अस्य मुखात् अधः पतति अपूपः। तत्क्षणे अकारान्तः पुल्लिंगः तत्क्षण शब्दः सप्तमी विभक्तिः एकवचनम् एव अव्ययः। अस्य सर्वनाम पुल्लिंग इदं शब्दः षष्ठी विभक्तिः एकवचनं मुखात् अकारान्तः नपुंसकलिंग मुख शब्दः पंचमी विभक्तिः एकवचनम् अधः अव्ययः पतति पत्लरि गतौ धातुः लट्लकार प्रथम पुरुषः एकवचनम् अपूपः अकारान्तः पुल्लिंगः अपूप शब्दः प्रथमा विभक्तिः एकवचनं निमज्जति निपूर्वक तुमस्जो शुद्धौ धातुः लट्लकार प्रथम पुरुषः एकवचनं च अव्ययः जले अकारान्तः नपुंसकलिंग जल शब्दः सप्तमी विभक्तिः एकवचनम्। स चासो क्षणश्च तत्क्षणः तस्मिन् तत्क्षणे उसी समय इसके मुख से रोटी नीचे गिरता है और जल में डूबता है। तेन खिन्नवदनः सह शनैः शनैः गृहं गच्छति। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं खिन्नवदनः अकारान्तः पुल्लिंगः खिन्नवदन शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं शनैः अव्ययः शनैः अव्ययः गृहम् अकारान्तः नपुंसकलिंग गृह शब्दः द्वितीया विभक्तिः एकवचनं गच्छति गम्लरि गतौ धातुः लट्लकार प्रथम पुरुषः एकवचनं। खिन्नवदनः विशेषणं सः विशेषणं कुक्कुरः विशेष्यः। खिन्नं वदनं यस्य सः खिन्नवदनः। उससे दुखी मुँह वाला वह धीरे धीरे घर जाता है। अहो मौर्ख्यम कुक्कुरस्य अहो अव्ययः मौर्ख्यम अकारान्तः नपुंसकलिंग मौर्ख्य शब्दः प्रथमा विभक्तिः एकवचनं कुक्कुरस्य अकारान्तः पुल्लिंगः कुक्कुर शब्दः षष्ठी विभक्तिः एकवचनं। मूर्खस्य भावः कर्मवा मौर्ख्यम। ओहो कुत्ते की मूर्खता। अतितृष्णा विनाशाय अतितृष्णा आकारान्तः स्त्रीलिंगः अतितृष्णा शब्दः प्रथमा विभक्तिः एकवचनं विनाशाय अकारान्तः पुल्लिंगः विनाश शब्दः चतुर्थी विभक्तिः एकवचनं। तृष्णाम् अतिक्रम्य अतितृष्णा अधिक तृष्णा विनाश के लिए होती है। इति चतुर्दशः पाठः।